नतीरभ्यनूषदव्राविर्भूपदरुणीर्यशसागोः ने सत्तमोदिधीतम् रोचदद्यौ रुद्रेव्यामुषसो भानुरत्त आसूर्यो बृहदस्तिष्ठदज्राङ्गृजुमत्येषु वृथिना च पश्यन् आदित्पश्चाबुबुधानाव्यक्षन्नादिग्रत्नम् धारयन् तद्युभक्तम् विश्वे विश्वासु दुर्यासु देवामित्रधिये वरुणसत्यमस्तु अच्छावोचयसु सुचानमग्निम् होतारम् विश्वभारसंविशिष्टम् सुच्यूधो अदृणन्नगवामन्धो न पूतम् परीषिक्तमंसोः विश्वेषापतिर्यज्ञियानाम् विश्वेषापतिर्मानुषाणाम् अग्निर्देवानामव आवृणानः सुमृळीको भवतु जातवेदाः यो मत्येष्वमृतऋता वा देवो देवेष्वरतिर्निधायि होतायुजुष्टो मह्नासु चध्यैः हव्यैरग्निर्मनूषयैरयध्यैः इह त्वम् सूनो सहसो नो अद्य जातो जाताम् उभयाम् अन्तरग्ने दूतयेयदेयुजानरश्वरजमुष्कान् मृषानः शुक्रांश्च अत्यावृधस्नो रोहिता घृतस्नो ऋतस्य मन्ये मनसायुविष्टा अन्तरीयसे अरुषायुजानो युष्मांश्च देवान् विषाचमर्तान् अर्यमनम् वरुणम् मित्रमेषामिन्द्रा विष्णोः मरुतो अश्विनोत स्वस्मो अग्ने सुरथः सुराधायेदुवः सुभविषे जनाय गोमाङ्ग्ने वीमाङ् अश्वी यज्ञो नृपः खासदमिदः प्रभृष्यः इलावाम् एषो असुरः प्रजावान् दीर्घो रयः पृथुपुत्रः स्वभावान् यस्तजिध्वम् जभरः सुष्मिदानो मूर्धानम् वा दतपते त्वाया भुवस्तस्य स्वतवायुरग्ने विश्वस्मात्सीमघायत ऊरुष्य यस्ते भरादन्नीयते चिदन्नम् निशिषम् मन्त्रमतिथिमुदीरत् आदेवयुरिणधते दुरोणे तस्मिन् रजध्रुवो अस्तु दास्वान् यस्त्वा दोषाय उषसि प्रशंसाद्विजम् वा त्वा गृणपते हविष्मान् अश्वो न स्वेदमाहेम्यावान्तमम् घासः पीपरोदास्वांसम् यस्तुभ्यमग्ने अमृताय जला सद्दुभस्ते गृणपते यतश्रुक् न स राजा स समानो वियोषन्नैनमम् हः परिवरतघायोः यस्य त्वमग्ने अध्वरम् जुजोषो देवो मत्तस्य सुधीतम् ररानः प्रीतेत सद्धोत्राविष्टासायस्य विधतो वृधासाः चित्तिव चित्तिम् चिनपद्विद्वान् पृष्ठेव भीता वृजिना चमर्तान् राजे च न स्वपत्याय देवतिथिम् चरास्वादितिमुरुष्य कविम् स सासुः कवयो दग्धानि धारयम् तो दुर्यास्वायोः अतस्त्वम् दृश्याङ्गग्नजेतान् भग्भिः पश्येरद्भूताम् अर्ययेवैः त्वमग्ने वाघते सुप्रणीतिः सुतसो माय विधते यविष्ठ रत्नम् भरससमानाय घृष्वे पृथश्चन्द्रमवसे दर्शनिप्राः अधाहयध्वजमग्ने त्वाजा बद्भिर्हस्तेभिश्च कृपातनूभिः तथम् न क्रन्तो अपसा भुरुजो ऋतम् ये वसुध्यासुषाणाः अधा मातुरुषसः सप्तविप्राजाये महि प्रथमा वेधसो नृ जिवस्पुत्रा अङ्गीरसो भवेमाद्रिम् ऋते मधनिनम् सुचन्ताः
अथायदानः पितरः परासः प्रत्नासो अग्नऋतमासुषाणाः सुचीदयन्तीधीतिमुक्थसा सह क्षमाः भिन्दन्तो अरुणीरपव्रन् सुकर्माणः सुरुचो देवयन्तो योनदेवाजनीमाधमन्तः सुजन्तो अग्निम् वृधन्त इन्द्रमूर्वङ्गव्यम् परिषदन्तो अग्मन् आयुधे वक्षुमति पश्वो अख्यद्देवानाम् यज्जनिमाञ्चुग्र मर्तानाम् चिदुर्वशीरगृभ्रन् वृधे चिदर्यमुपरस्यायोः अकर्मते स्वपासो अभूमऋतमावस्रन्नुषसो विभातीः अनूनमग्निम् पूरुधासुश्चन्द्रम् देवस्य मर्वेदतश्चारुचक्षुः एताते अग्नौचथानि वेधो वोजामकपजेताजूषस्व उच्छोचस्व गृणिवस्य सो नो महो राजः पूर्वारप्रयन्धि आवो राजानमध्वरस्य रुद्रम् होतारम् सत्ययजम् रोदस्योः अग्निम् पुरातनयित्नो रचित्ताद्धिरण्यरूपमपासे गृणध्वम् अजम् योनिश्च कृमाजम् भयन्ते जायेवपत्य उशती सुपासाः सर्वाधीनः परिवीतो निशीते मावूते स्वपाकप्रतीचीः आसृण्वते अद्रेपिताय मन्नानुचक्षसे सुमृळीकाय वेधः देवाय स्वस्तिमृताय संसग्रावे वसोतामधुषत्यमीडे कुञ्चिन्नः संज्ञा अग्ने अस्य ऋतस्य बोद्धृतयस्वाधीः कदा उत्थासधमाद्यानि कदा भवन्ति सख्या गृहेते कथा हतद्वरुणाय त्वमग्ने कथा दिवे गर्हसे कन्न आगाः कथा मित्राय मीरुषे पृथिव्यै प्रभकर्जम्ने कद्भगाय कद्धिष्ण्या सुवृधसानो अग्ने कद्वाताय प्रतापसे सुभञ्जे पर्यज्वनेन सत्यायक्षे ब्रवः कदग्ने रुद्राय नृघ्ने कथा महे पुष्टिम् भराय पूष्णे कद्रुद्राय सुमघाय हविर्दे कद्विष्णवमुरुगाय जरेतो ब्रवः कदग्ने शरवे बृहत्यै कथा सर्धाय मरुतामृताय कथा सूरे बृहते पृच्छमानः प्रतिभ्रमोदीतये तुराजसाधादिवो जातवेदश्चिकित्वान् ऋतेन ऋतम् निजातमीढ आगो रामास च मधुमत्पक्वमग्ने कृष्णा सतीरुषदाधासि नैषाजामर्येण पजसा पीपाय ऋतेन हिष्माः वृषभश्चिदक्तः पुमान् अग्निः पजसा वृष्ट्येन अस्मन्दमानो अचरद्वजोधा वृषाः शुक्रम् दूदुहे शिरूधाः ऋतेनाद्यम् जसन्भिदन्तः समङ्गीरसो नमन्तगोभिः सुनन्दनः परीषदन्नुषा स मा विश्वरभवज्जाते अग्नौ ऋतेन देवीरमृता अमृक्ता अर्णोभिरापो मधुमद्भिरग्ने वाजीन सर्गेषु प्रस्तुभानः प्रसदमित्स्रवीतवेदधन्युः मागस्य यक्षम् सदमिद्धुरो गामावेशस्य प्रमिनतो मापेः मा भ्रातुरग्ने अनृजोर्गृणम् वेर्मासख्युर्दक्षम् रिपोर्भुजेम रक्षाणो अग्ने तव रक्षणे भीरा रक्षाणः सुमखप्रीणानः प्रतिस्फुरविरूजपीड्वम्भो जहि रक्षो महीचिद्वावृधानम् येभिर्भवसुमनाः अग्ने अर्कैरिमास्मृसमन्नाभिः सूरवाजान् उत ब्रह्माण्यङ्गिरोजुषस्वसन्ते स्वस्तिर्देवमाता जनेत एता विश्वा विदुषे तुभ्यम् वेधो नीथान्यग्ने निन्यावचांसि
निवचन कवचेकाव्यान्यसंसिषम् मतिभिर्विप्रमुक्तैः कृणश्वपाजः प्रसीदिन्न पृथ्वीम् याहि राजे वामवाङ्गिभेन विश्वेमनुप्रसीदिन्द्रूनानोस्तासि विद्य रक्षसस्तपिष्टैः तव भ्रमास आशुजापदन्त्यनस्पृशधृषतासो सूचानः तपूंशयज्ञे जिह्वापदङ्गानसंदितो विसृज विश्वगुल्काः प्रतिस्पसो विसृजतूर्णीतमो भवापायुर्विशो अस्या अदब्धः यो नो दूरे अघसं सोयो अञ्जग्नेमागिष्टे व्यधिरादधर्षीत् उदग्ने तिष्ठ प्रत्यादरश्वन्या अमित्राङ्गोषधात्तिग्महेते यो नो अरादिं समिधानचक्रे नीचादन्धक्षदसन्नशुष्कम् ऊर्ध्वो भवप्रतिविद्याध्यस्मदाविष्कृष्वदेव्यान्यग्ने अवस्थिरातनिहियादजूनाम् जामिमजामिम् प्रवृणीहि शत्रून् स ते जानादिसुमतिम् यविष्ठजयीवते ब्रह्मणे गातुमैरत् विश्वान्यस्मै सुदिनानि राजोद्युम्नान्यर्यो विदुरो अभिद्यौत् सेदग्ने अस्तु सुभगः सुदानुर्यस्त्वा नित्येन हविषाय मुक्तैः विप्रेषति स्व आयुषितुरो ने विश्वे तस्मै सुदिना सा दृष्टिः अर्चामिते सुमतिम् घोष्यर्वाक्सन्ते भावाता जरतामियङ्गीः स्वस्वास्वासुरथा मज्जये मास्मे क्षत्राणि धारयेरनुद्यून् इह त्वाहुर्याचरेतु पद्मम् दोषावस्तर्दि दिवाम् समनुद्यून् क्रीडन्तस्त्वा सुमनसः सभेमाभिद्युम्नातस्थिवाम् सोजनानाम् यस्त्वा स्वस्वस्विहिरण्यो अग्नमुपजादिवसुमतारथेन तस्य त्राता भवसि तस्य सखायस्त आदित्यमानुषग्जुजोषत् महोरुजामि बन्धुतावचोभिस्तन्मावितुर्गोतमाधन्वीयाय त्वन्नो अस्य वचसस्तिकिद्धिहोतर्यविष्टसुक्रतोदमूनाः अस्वप्रजस्तरणाय सुसेवातन्द्रासो वृकाश्रमिष्ठाः ते पायवः सध्यम् च निषज्याग्ने तव नः पान्तमूर ये पायवो मामतेयम् ते अग्ने पश्यन्तो अन्धम् दुरितादरक्षन् रक्षतान् सुकृतो हेदादिप्सम् दयद्रिभवो नाह देवो त्वया वयम् स धन्याः सोदास्तव प्रणीत्यस्यामवाजान् उभाशंसा सूदयसत्यदातेन क्षुजाग्रेणुह्यह्रयाण अजाते अग्ने समिधा विधेम प्रतिस्तोमम् सस्यमानम् गृभाय दहाससो रक्षसः पार्यास्मान् गृहो निमित्रमहो अभज्यात् भद्रन्नो अपि वादयमनाः हरिः ॐ वैश्वानराय वीरुषे सजोषाः कथादासे माग्ने बृहद्भाः अनूनेन बृहतामक्षथेनोपस्तभायदुपमिन्नरोधाः माणिम् ददय इमाम् मह्यम् राजिम् देवो ददौ मत्याय स्वधावान् आकाशकृत्सो अमृतो विचेता वैश्वानरोऽमृतमो यक्वो अग्निः सामद्विवर्गामहि जिग्मभृष्टिः सहस्ररेता वृषभस्तु विष्मान् पदम् न
प्रदाम् अग्निर्भवसद्दिग्वजम् भस्तविष्टेन शोचिषा यः सुराधाः प्रिये विनन्ति वरुणस्य धाम प्रिया मित्रस्य चेततो ध्रुवाणि अभ्रातरो न जोषणोऽव्यन्तः पतिरिपो न जनयो दुमेवाः पापासः सन्तो अनृता सत्या इदम् पदमजनता गभीरम् इदम् मे अग्ने कियते पावकामी न ते गुरुर्भारम् नमन्न बृहद्दधातधृषदा गभीरम् यः त्वम् पृष्टम् प्रजासा सप्तधातु तमिन्वे एव स मनसा मानमभिक्रत्वा पुनतीधीतिरस्याः सस्य मन्नधिकारुकृष्णेरग्रेरुव आरूपितम् जपारु प्रवाच्यम् वच शक्तिम् मे अस्य गुहाहितमुपनिग्वदन्ति यदुश्रिया नाम पवारी भव्रन्पादिप्रियम् नृपो अग्रणम् पदम् वेः इदमुत्यन्मही महामनीकम् यदुश्रिया स च तपूर्व्यम् गौः ऋतस्य पदे अधिरीद्यानम् गुहारघुष्यद्रघुयद्विवेद अधद्युदानः पित्रोऽस्य चासामनुतगुह्यम् चारुकृष्णेः मादुष्पदे परमे अन्तिषद्गोर्विष्णः स्वोजिषः प्रजतस्य जिह्वा ऋतम् वोचे नमसा पृच्छमानस्तभाससा जातवेदो यदीदम् त्वमस्य क्षायसि यद्धविश्वम् दिवि यदुद्रवीणम् यत्पृथिव्याम् किन्नो अस्य द्रवीणम् कद्धरत्रम् विनो वोचो जातवेदश्चिकित्वान् गुहाध्वनः परमम् यन्नो अस्य रेकोपतनम् न निदाना अगन्मा कार्यादा मजुना कद्धवाममच्छागमेव रघवो न वाजम् कदा नो देवीरमृतस्य पत्नी सूरो वर्णेन तदनन्नुषासाः अनिरेण वचसा फल्वेन प्रतीत्येन दधुना कृपासाः अधाते अग्ने किमिहावदञ्चनायुधास आसदासजन्ताम् अस्य श्रिये संविधानस्य वृष्णोपसोरवीकम् दमारूरोच सद्वसानः सुदृशीकरूपः क्षितिर्नराजा पूर्वारो अद्यौत् ऊर्ध्वभूषणो अध्वरस्य होदरग्ने तिष्ठ देवता तायजीयान् त्वम् हि विश्वमभ्यसिमन्वप्रभेदसश्चित्तिरसि मनीषाम् अमूरोहोतान्यसादिभिक्ष्मा अग्निर्मन्त्रो विदधेषु प्रचेताः ऊर्ध्वम् भानुम् स विदेवासेन्नेतेव धूमम् स्तभाजतु पद्याम् यदासु चूर्णीरातिनी धृताची प्रदक्षिणि देवतादिमुराणः उदस्वरुर्नवजानाक्रः पश्वो अनक्तिसुधीतः सुमेकाः स्तीर्णे बर्हिषि समिधाने अग्नासूर्ध्वो अध्वर्युर्जुजुषाणो अस्तात् पर्यग्निः पशुपानहोता त्रिभिष्ट्येदि प्रतिवपुराणः परित्मनामितद्रूरे दिहोताग्निर्मन्द्रो मधुपचारुता वा द्रवणङ्गस्य वाजिनो न शोकाभयम् ते विश्वाभुवनायदभ्राट् भद्राते अग्ने स्वनैकसन्द्रिर्घोरस्य सतो विषूणस्य चारुः न यत्ते शोचिस्तमसावरणम् तनध्वस्मानस्तन्वीरे पाधुः न यस्य साधुर्जनीतो न वारिणमातराः पितरानूचिदिष्टौ अथा मित्रो न सुधीतः पावको ओग्निर्दीदायमानुषीषु भिक्षु
वीर्यम् पञ्चजीजनम् संवसानास्वसारो अग्निम् मानुषीषु भिक्षु उषर्बुधमथर्यो ओनदन्तम् शुक्रम् स्वासम् परसम् न दिग्मम् तवत्ये अग्ने हरितो घृतस्नारोहिता सरिज्वम् च स्वञ्चाः अरुषासो वृषणऋजमुष्काः देवतादिमह्वन्तदस्माः ये हत्ये ते सहमाना अजासस्त्वेषासो अग्ने अर्चयश्चरन्ति श्येनासो न तु वसनासो अर्थम् विश्वनसो मारुतम् न श्रद्धाः अकारि ब्रह्म समिधानतुभ्यम् संसात्युक्थम् यजते व्यूधाः होदारमग्निम् मनुषो निषेदुर्नमस्यन्त भुसिजः संसमायोः अयमिह प्रथमोधायिधातृभिर्होता यजिष्ठो अध्वरेष्वीड्याः यमप्नवानो भृगवो विरुचर्मणेषु चित्रम् बिभ्वम् विषेवीसे अग्ने कदाच आरुषद्भुवद्देवस्य चेतनम् अधाहित्वा जगृभिरेमर्तासो भिक्ष्वीड्यम् कृतावानम् विचेतसम्पश्यन्तोऽद्यामि वस्त्रुभिः विश्वेरामध्वराणाम् हस्कर्तारम् दमे दमे आशुम् दूतम् विवस्वतो विश्वायश्चर्षणीरभि आदभ्रः केतुमाजवो भृगबाणम् विषेवीशे तमीम् गोतारमारुषश्चीरित्वाम् सन्निषेधिरे रण्वम् पावकसोचिषम् यजिष्ठम् सप्तधामभिः तम् सरस्वतीषु मादृषु वनाभीतमश्रितम् चित्रम् सन्तम् गुहाहितम् सुवेदम् पूजिदर्थिनम् सदस्य यद्वियूदासस्मिन्नूधन् कृतस्य रामन् प्रणयम् तदेवाः महाग्निर्नमसारातहम् व्योमेरध्वराय सदमिधृतावाः नेरध्वरस्य दूत्यानि विद्वानुभे अन्तारोदसी सञ्चिकित्वान् दूतयीयसे प्रतिवपुराणो विदुष्टरो दिव आरोधनानि कृष्णन्तये मरुसदः पुरोभाश्च हृष्मा अर्चर्वपूषामिदेकम् यदब्रवीता दधते गर्भम् सद्यश्चिज्जातो भवसि दूतः सद्यो जातस्य ददृशा नमोजो यदस्य वातो अनुपाति शोचिः वृणक्ति जिग्मामतसेषु जिह्वाम् शिराजन्नादयते विजम्भैः त्रिषु यजन्नादृषुमावक्ष त्रिषुम् दूतम् कृणुते यः वो अग्निः वातस्य मेलिम् सजते निजूर्वम् नासुम् न वाजयते हिन्वे अर्वा दूतम् वो विश्ववेदम् हव्यवाहममर्त्यम् यजिष्ठमृञ्जसे गिरा स हि वेदावसूधितिम् महा आरोधनम् दिवः स देवान्येह वक्षति स वेददेव आनमम् देवाङ्कृतायते दमे दातिप्रियाणि चिद्वसु स होदासे दूत्यम् चिकित्वा अन्तरीयते विद्वान् आरोधनम् दिवः ये स्यामजे अग्नये ददासुर्हव्यदादिभिः ययीम् पुष्यम् त इन्धते ते राजाते सुवीर्यैः सवांसो विसृण्विरे ये अग्नादधिरे दुवाः अस्मे राजो दिवे दिवे सञ्चरन्तु पुरस्पृहाः अस्मे वाजासयीरताम् सविप्रश्चर्षणीनाम् समसामानुषाणाम् अधिक्षिप्रेव विद्यति अग्ने मृळमहाम् असिजजीमादे भयुञ्जनम्
येथ बर्हिरासदम् समानुषेषु दूलभो भिक्षुप्रावीरमर्त्यः दूतो विश्वेषाम् भुवत् सद्मपरिनीयते होता मन्द्रोदिविष्टिषु उपतमोदानिषीदति उरग्ना अग्निरध्वरभूतो गृहपतिर्दमे उत ब्रह्मानिषीदति वेशिष्यध्वरीयतामुपभक्ता जनानाम् हव्या च मानुषाणाम् वेषीद्वस्य दूत्या अञ्जस्य जुजोषो अध्वरम् हव्यम् वर्तस्य वोढवे अस्माकम् जोष्यध्वरमस्माकम् यज्ञमन्दिरः अस्माकम् शृणुधीहवम् हरिते दूलभो रथोऽस्माम् अश्नोतु विश्वताः येन रक्षसि दासुषाः अग्नेतमद्या स्वम् न स्तोमैः क्रतुम् न भद्रम् हृदि स्पृशम् हृद्यामातवोहैः अदाह्यग्ने क्रतोर्भद्रस्य दक्षस्य साधोः रथेर्गतस्य बृहतो बभूथ येभिर्नो अर्कैर्भवानो अर्वाम् स्वा अर्णज्योतिः अग्ने विश्वेभिः सुमना अनीकैः आभिष्टे अद्यगेर्भिर्गृणन्तोऽग्नेदासेम प्रते दिवो नस्तनयन्ति सुष्माः तपस्वादिष्टाग्ने सन्दृष्टिरिदाचिदह्न गिदाचिदक्तोः श्रिये रुक्मो नरोचत उपागे घृतम् अभूतम् तनूररेपाः सुचीरण्यम् तत्ते रुक्मो नरोचत स्वधावः कृतम् चिद्धिष्मासने विद्वेषोऽग्नगिनोषिवर्तात् युद्धा यजमानादृतावः शिवानः सख्या सन्दुभ्रात्राग्नेः देवेषु जुष्मे सा नो नाभिः सदने सस्मिन्नूधन् भद्रन्ते अग्ने सहसिन्ननीकमुपाक आरोचते सूर्यस्य दृशदृशेन दृशेन कयाचितरोक्षितम् दृश आरूपे अह्नम् ऋषाह्यग्ने गृणते मनीषाम् खम् वेपसातु विजातस्तवानः विश्वेभिर्यद्भावनः शुक्रदेवैस्तन्नो रास्वसुमहो भूरिमन्म सुतरग्ने काव्यास्त्वन्मनीषास्त्वदुग्धा जायन्ते राध्यानि सुधे चिद्रवीणम् वीरपेशा इच्छाधीये दासुषे मत्याय त्वद्वाजीवाजम्भरो विहाय अभिष्टिकृज्जायते सत्यसुष्मः त्वद्रयर्देवजूतोमजो भस्त्वदासुर्जूजुवाम् अग्ने अर्वा त्वामग्ने प्रथमम् देवयन्तो देवम् मत्ताः अमृतमन्त्रजिह्वम् देशोजुधमाविवासन्ति धीभिर्दमून सङ्गृहपतिममूनाम् आरे अस्मदमतिमारे अम्ह आरे विश्वाम् दुर्मतिम् यन्निपासि दोषाशिवः सहससूनो अग्नेयम् देवाजिस्सजसे स्वस्ति यस्तामग्नजिनधते यतस्रग्यस्ते अन्नम् कृणवत्सस्मिन्नहन् ससुज्यम् नैरभ्यस्तप्रसक्षत्तवक्रत्वा जातवेदश्चिकित्वान् यद्भङ्गस्ते जभरच्छस्रमाणो महो अग्ने अनीकमास पर्यन् सजीधानः प्रतिदोषामुषा सम्पुष्यम् रजम् स च ते घ्नमित्रान् अग्निरीसे बृहतः क्षत्रियस्याग्निर्वाजस्य परमस्य राजः तथादिरत्नम् विधते जविष्ठो व्यारुषङ्मत्याय स्वधावान् यच्चिद्धिते पुरुषत्राय विष्टादिक्तिभिश्च घृमाकच्चिदागाः
कृधीष्वा अस्मान्वीतेरणागान्व्येनाम् जितिस्रथो विश्वगग्ने महश्चेदग्नयेन सो अभीकभूर्वाद्देवानामुतमर्त्यानाम् माते सखायः सदमिद्रीषा भयच्छातोकायतनयाय संयोः यथा हत्यद्वसवो गौर्यम् यत्पदिशिताममुञ्चताय जत्राः येवोष्वा अस्मन्मुञ्जताव्यम् हप्रतायज्ञे प्रधरन्नायुः प्रत्यग्निरुडसामग्रामख्यद्विभातीनाम् सुमनारत्नधेयम् यातमश्विना सुकृतो दुरो नमुत्सूर्यो ज्योतिषा देवयेति ऊर्ध्वम् भानुम् सविता देवो अस्रे द्रप्सम् दविध्वर्गविषो न सत्त्वा अनुव्रतम् वरुणो यन्ति मित्रो यत्सूर्यम् दिव्यारोहयन्ति यम् देवन्तमासे विवृचे ध्रुवक्षे वा अनवस्यन्तो अर्थम् तम् सूर्यम् हरितः सप्तजह्वीस्पसम् विश्वस्य जगतो वहन्ति वहिष्ठेभिर्विहरण्यासितम् धूमभव्यजन्नसीतम् देववस्म दविध्वतो रश्मयः सूर्यस्य धर्मेवाधुस्तमो अप्स्वा अन्तः अनायतो अनिबद्धः कथायन्यम् वक्तानोपपद्यतेन कजाजातिस्वथया कोददर्शदिवस्कम्भः समृतः पादिनाकम् प्रत्यग्निरुषसोः जातवेदा अक्षद्देवो रोचमानामहोभिः आरुगायारथेनेवम् यज्ञमुपनो जातमच्छ ऊर्ध्वम् केतुम् सविता देवो अस्रे ज्योतिर्विश्वस्मै भुवनाय गृह्णन् आप्राज्या वा पृथिवी अन्तरिक्षम् विसूर्यो रश्मिभिश्चेकीतानः आवहन्त्यरुणीर्ज्योतिषागान्मही चित्रा रश्मिभिश्चेकीताना प्रबोधयन्ती सुपिताय देव्यो उषायीयते सुयुजारथेन आवाम् वहिष्ठा जिहते वहन्तु रथा अश्वासपुषसोऽव्यूष्टौ इमे हि वाम् मधुपेयाय सोमा अस्मिन् यज्ञे वृषणामादयेथाम् अनायतो अनिबद्धः कथायन्यम् वक्तानोपपद्यतेन कयाजातिस्वधया कोददर्शदिवस्कम्भः समृतः पादिनाकम् अग्निर्होता नो अध्वरे वाजी सन्परिणीयते देवो देवेषु यज्ञियाः परित्रिविष्ट्यध्वरम् यात्यग्निरथीरीह आदेवेषु प्रचोदधत् परिवाजपतिः कविरग्निर्हव्यान्यक्रमीत् दधद्रत्नानि दासुषे अयम् यः सृञ्जये पुरो दैवपाते स विद्यते युवामित्रदम्भनः अस्य घावीरजीवतोऽग्नेरीशीतमर्त्याः किग्मजम्भस्य मीरुषाः तमर्वम् तन्नसाः नसिमर्षन्न दिवः शिशुम् मर्मृज्यन्ते दिवे दिवे बोधद्यन्माहरिभ्याम् कुमारः साह देव्यः अच्छानहूत उदरम् उदत्याय जता हरी कुमारात् साह देव्यात् प्रजाता सद्य आददे येष वाम् देवावश्विना कुमारः साह देव्यः दीर्घायुरस्तु सोमकः तम् युवम् देवावश्विना कुमारम् साह देव्यम् दीर्घायुषम् कृणोतन आसत्यो यातु मघवान् विजीषीद्रवम् तस्य हरय उपनः
तस्मादिदम् धस्सुषुमा सुदक्षमिहाभिभित्वम् कारते गृहाणः अवस्य सूराध्वनो नान्तेऽस्मिन्नो अद्य सवने वन्दध्यैः संसात्युक्तमुसने एव वेधाश्ची विदुषे असुर्यायमन्म कविर्निन्यम् विदधा निसाधन् वृषायस्येकम् विपिपानो अर्चात् जनः सप्तकारूनह्ना चिच्चक्रर्भजुना गृह्णन्ताः स्वार्यज्ञेति सुदृशीकमर्कैर्महिज्योतिरुचर्यद्धवस्तोः अन्धातमाम् सिद्धीता विचक्षेभ्यश्चकारनृतमो अभिष्टौ पक्ष इन्द्रो अमितमृजेषु उभे आवत्प्रौ रोदसी महित्वा अधश्चिदस्य महिमा विरेच्यभियो विश्वा भुवना बभूव विश्वायक्रोलर्याणि विद्वानपोरीरे च सखीभिर्निकामैः अस्मान् चिद्येभिर्वचोभिर्भजम् गोमन्तमुसिजो विवौरुः अपोरित्रम् बभ्रिवाम् सम्पराहन् प्रावत्ते वाजम् पृथिवी सचेताः रार्णाम् समुद्र्याण्येनोः पतिर्भवन् सूरधृष्णो अपोयदद्रिम् पुरुः तदर्दराविर्भूवत्सरमा पूर्व्यन्ते सनो नेता वाजमादर्शि भूरिम् गोत्रारुजन्नङ्गीरोभिर्गणानः अच्छा कविन्द्रिमणोगा अभिष्टौ स्वर्षादामघवन्नाधमानम् ऊतिभिस्तमीषणोद्युम्नहूतौ निमायाभानब्रह्मादस्यूरर्त आदस्युघ्नामनसायाह्यस्तम्भुवत्ते कुत्सः सख्येनिकामः श्रेयो निषदतम् स्वरूपाविवाहम् चिकित्सधृतसिद्धनारी यासि कुत्सेन सरथमपश्यस्तोतो वातस्य हर्योरीशानः हृद्रावाजन्नगध्यम् जिजोषम् कविर्यदहन् पार्याय भूषात् कुत्साय दुष्ट्रमरुणन्दिबर्हिः प्रवित्वे अन्नः कुजवम् सहस्राः सद्योदस्योन्प्रवृणकुत्सेन प्रसूरश्चक्रम् बृहतादभीके त्वम् विप्रम् मृगजम् सुशुभाम् स मृजिष्वनेवैदधिनाय रन्धीः पञ्चासः कृष्णानि वपः सहस्रात् कन्दपुरो जरिमा विदर्दः सूर उपाके तन्वा अन्धधा नो वियत्ते चेत्यमृतस्य वर्पाः मृगो न हस्तीतमीषीमुषा नः सिंहो न भीम आयुधानि बिभ्रत् इन्द्रम् कामावसूयन्तो अग्मान् सर्मेलेन सवने चकानाः श्रवस्य वस्य समाना स मुक्थैरोगो नरण्वा सदृशीव पुष्टिः तमेद्वयिन्द्रम् सुभवम् भुवे मयस्ता चकारनर्याः पुरूणि यो मावते चरित्रे गध्यम् जन्मक्षुवाजम्भरादि स्वार्गराधाः यज्ञायदन्तरसनिःपदादिकस्मिञ्चिच्छूरमुहुके जनानाम् घोरायदर्यसमृतिर्भवात्यधस्मानस्तन्वो बोधिगोपाः भुवो विदा वामदेवस्य धीनाम् भुवः सखा वृको वाजसातौ वामनो प्रमादिमाजगन्मोरुशंसो चरित्रे विश्वधस्याः येभिर्नृभिरिन्द्रत्वाजुभिष्ट्वा मघवद्भिर्मघवन् विश्व आजौ जावो नद्युम्नैरभिसन्तो अर्यः क्षपो मादेव सरदश्च पूर्वीः ये वेदिन्द्राय वृषभाय वृष्णे ब्रह्मा कर्म मृगवो नरथम् नोचिद्यथा नः सख्या विजोषदसन्न उग्रोः वितातनूपाः
नो स्तुतयम् रणो गृह्णानयिषम् चरित्रे नद्यो ओनपीपेः अकारिते हरिभो ब्रह्मणव्यम् धियास्यामरच्छः सदासाः त्वम् महान् इन्द्रतुभ्यम् रक्षानमुक्षत्रम् मह्मनामन्यतद्योः त्वम् रत्नम् सवसा जघन्वान् शिरसिन्धोम् ग्रहीणा जग्रसानान् तवद्विषोजनीमन्रेजदद्यौरेजद्भूमिर्भियसा स्वस्य मन्योः विघायन्त सुब्भा अपर्वदास आर्दम् धन्वानि शरयम् तापाः भिरणद्गिरिम् सवसा वज्रमिष्णन्वा विष्णुन्वानः सहसा नभोजाः वधीवृत्तम् वज्रेण मन्दसानः सरन्नापोजवसा हतवृष्णीः सुवीरस्ते जनितामन्यदद्योलिङ्गस्य कर्ता स्वपस्तमोऽभूत् ययीम् जजानः स्वर्यम् सुभद्रमनवच्छुतम् सदसो न भूम यजेकयच्छामयदिक्प्रभूमा राजा कृष्टीनाम् पूरहूत इन्द्राः सत्यमे नमनु विश्वे मदन्ति रातिम् देवस्य गृणतो मघोनाः सत्रा सोमाः अभवन्नस्य विश्वे सत्रामदासो बृहतो मदिष्ठाः सत्रा भवो वसूपतिर्वसूनाम् दत्ते विश्वा अधिथा इन्द्रकृष्टीः त्वमधः प्रथमम् जायमानो मे विश्वा अधिथा इन्द्रकृष्टीः त्वम् प्रति प्रपद आसया नमहिम् वज्रेण मघवन्विदृष्टः सत्राहनम् तादृशम् त्वम् रवीन्द्रम् महामापानम् वृषभम् सुभद्रम् हन्तायो भृत्नम् सनीतो तवाजम् दाता मघानि मघवाः सुराधाः अयम् मृतश्चादयते समीचीर्य आजिषु मघवाः शृण्वयेकाः अयम् वाजम् भरतियम् सरोष्यस्य प्रियासः सख्ये स्याम अयम् शृण्वे अधजयन्नयमुतः प्रकृते युधागाः यदा सत्यम् क्रीणुते मन्यमिन्द्रो विश्वम् दृढम् भजतयेजदस्मात् समीन्द्रो गाजयः संहिरण्यादमस्विजा मघवायोः पूर्वीः येभिर्नृभिर्नृतामो अस्य साकैराजो विभक्ता सम्भरश्च वस्वाः कियत्स्विरिन्द्रो अध्येति मातुः कियत्पितुर्जनितुर्यो जजान यो अस्य सुष्मम् मुहुकैर्यत्ति वातो न जूतस्तनयद्भिरभ्रैः क्षीयन्तम् त्वमक्षीयन्तम् कृणोति यत्तिरेणुम् मघवाः समूहम् जलरसनीवान्यभज्यौ ऋतस्तोतारम् मघवावसौधात् अयम् चक्रमीषणत्सूर्यस्य न्येत संवीरमत्सृमाणम् आकृष्णयीम् जुगुलानो जीघर्ति त्वजो बुद्धेरजसो अस्य योनौ असिज्ञाम् यजमानो न होता गव्यन्त इन्द्रम् सख्याय विप्राः अश्वायन्तो वृषणम् वाजयन्तः जनीयन्तो जनितामक्षीतो दिवाच्यावयामो वतेन कोशम् त्रातानो बोधितदृशान आभिराभिख्यातावद्भिदा सोम्यानाम् सखा पिता पितृदेवः पितॄणाम् कर्ते मुलोकमुसदेव योधाः सखीयतामपिता बोधिसखा गृणानयन्द्रस्तुवतेव योधाः वयम् ह्याते च कृमासबाध आभिः समीभिर्महयन्त इन्द्र श्रुत इन्द्रो मघवायद्ध वृत्रा भूरीण्येको अप्रतीनिहन्ति अस्य प्रियोजरितायस्य धर्मन्नकिर्देवा पालयन्तेन मत्ताः येवानिन्द्रो मघवाः विरप्सीकरः सत्याचर्षणीधृत नर्वा
त्वम् राजा जनुषाम् देह्यस्मे अधिस्रवो माहीनम् यज्जरित्रे नो श्रुत इन्द्रनो गृह्णानयिषम् चरित्रे नद्यो ओ न पीबे अकारिते हरिवो ब्रह्मणव्यम् धिया स्यामरथ्य सदासा